शोभाम्य गुरुभ्यो नमः परम गुरुभ्यो नमः परापर गुरुभ्यो नमः दक्षिणे गणेशाय नमः अग्रे दुर्गाय नमः पृष्ठचक्रपालाय नमः मध्ये भगवान् सूर्यनारायणाय नमो नमः। अथ मध्य ऊर्ध्वक्रमेण तालक्रमं कृत्वा चुडिका मुद्रयादि नमः अग्नये नमः जमाय नमः नैऋताय नमः वरुणाय नमः वैद्य नमः कुबेराय नमः ईश्वराय नमः ब्रह्मणे नमः इंद्रानंदाय नमः इंद्रमानवत गर्भस्य मग्नर्ज्यामग्निदेवता जामगम सदा प्रातो नैऋत्या निरुता प्रभो पश्चिमे वरुण पातु मध्ये वैदेवता उत्तरे धनंद पातु शमीश्वर प्रभो ऊर्ध्ववितामह पातु अनंत विभूषणा एवं दशदिश रक्षा कुर्वन्तु देवता गणा। ऐमिति मन्त्रेण रक्तवर्णं पुष्पं नीत्वा शिखाय रत्नीयात्। स्वाहा घंटा दिए बजे दियो राक्षसास पिशाचस्य वेतालस्य विनायकान् कुण्डकपदेन भगवन्निकारका गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुरु। ओम सहस्रशीर्षा ओम सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रदार सदुनि सकल सृष्ट्या पुरुषसंगुलम पुरुषेदं सर्वं सर्वे।